नमः सर्वेभ्यः। अस्माकं समासवर्गे भवतां सर्वेषां स्वागतं। मम स्क्रीन् न दृश्यते इति भाति। एकनिमिषं लागिन् करोमि। There are 6 participants in the conference. ओके, तर्हि इदानीं मम स्क्रीन् दृश्यते खलु? उपपदसमासः इति विषयः अनुवर्तते। उपपदसमासः इति विषयः अनुवर्तते। तत्र कृदन्तप्रकरणे सूत्राणाम् अध्ययनात् प्राक् मया चिन्तितम् अत्र सूत्राणां ज्ञानार्थं तत्र काचित् परिभाषा वर्तते, तस्य ज्ञानम् अपेक्षितम् इति कृत्वा परिभाषायाः अध्ययनं प्रथमतया कृत्वा तत्पश्चात् कृदधिकारे सूत्राणाम् अध्ययनं कुर्मः पुनः। अतः अत्र एकं सूत्रमस्ति, वास्वरूपो स्त्रियाम् इति सूत्रं, तद् एकवारं पठामः। तत्र विजयलक्ष्मी भगिनी भवती गतवर्गे पठितवती, तर्हि पुनः एव पठित्वा प्रतिपादयतु अत्र किमस्ति। विजयलक्ष्मी भगिनी श्रूयते वा? भगिनी विजयलक्ष्मी, वास्वरूपो स्त्रियाम् इति सूत्रं भवती गतवर्गे पठितवती, पुनः एकवारं पठित्वा प्रतिपादयतु। अस्तु। वा स्वरूपो स्त्रियां, वा असरूपः अस्त्रियाम् इति सूत्रस्य अर्थम्। अत्र तृतीयाध्यायस्य प्रथमपादे 94तमं सूत्रम्। अस्मिन् धात्वधिकारे 3191 इति आरभ्य तृतीयाध्यायस्य अन्तपर्यन्तम् असमानरूपः अपवादप्रत्ययाः वा बाधको भवति स्त्रियं वर्जयित्वा परिभाषेयम्। अस्मिन् धात्वधिकारे असरूपः अपवादप्रत्ययः उत्सर्गस्य बाधको वा स्यात् स्यधिकारोक्तं विना। अस्मिन् धातु अधिकारप्रकरणे उत्सर्ग अपवादशास्त्राणां बाध्यबाधकभावस्य नियमः वर्णितः अस्ति। शास्त्रे सामान्यरूपेण कार्यविधायकम् अङ्गम् उत्सर्गः तथा विशेषरूपेण बाधकम् अङ्गम् अपवादः इति कथ्यते। सामान्यनियमानुसारं विशेषशास्त्रम् उत्सर्गशास्त्रं नित्यमेव बाधते, परन्तु अस्मिन् धात्वधिकारसूत्रे अयं नियमः परिवर्तितः भवति। अत्र यदि उत्सर्ग अपवादयोः प्रत्ययोः रूपं परस्परम् असमानं भवति तर्हि अपवादशास्त्रम् उत्सर्गशास्त्रं नित्यं न बाधते, अपि तु विकल्पेन बाधते। अर्थात् अत्र सामान्यप्रत्ययाः अपि भवन्ति, विशेषप्रत्ययाः अपि सिद्ध्यन्ति, परन्तु एषः विकल्पविधिः स्त्रियाम् इति अधिकारसूत्रस्य अन्तः पठितेषु प्रत्ययेषु कदापि न प्रवर्तते। समानं रूपं यस्य सः सरूपः, न सरूपः असरूपः, न स्त्री अस्त्री, तस्याम् अस्त्रियां वा अव्ययपदम्, असरूपः प्रथमान्तम्, अस्त्रियां सप्तम्यन्तं त्रिपदम् इदं सूत्रम्। तत्रोपपदं सप्तमीस्थम् इत्यस्मात् सूत्रात् तस्य इत्यस्य अनुवृत्तिः भवति। तथा च उत्सर्गस्य अपवादप्रत्ययः बाधकः स्यात्। तथा च उत्सर्गस्य
तथा च तत्रोपपदं सप्तमीस्थम् इत्यस्मात् सूत्रात् तत्र इत्यस्य अनुवृत्तिः तस्य इति न एवं तत्रोपपदं सप्तमीस्थम् इत्यस्मात् सूत्रात् तत्र इत्यस्य अनुवृत्तिः भवति तथा च उत्सर्गस्य अपवादप्रत्ययः बाधकः स्यात् इत्यादीनां पदानाम् अध्याहारः क्रियते अनुवृत्तिसहितसूत्रम् असरूपः अपवादप्रत्ययः वा बाधकः अस्त्रियाम् सूत्रमस्ति वा असरूपः अस्त्रियाम् इति अत्र सूत्रस्य पूर्वं विवरणं दत्त्वा अर्थः किम् इति वदामि वा इति विकल्पसूत्रम् इति अस्माकं ज्ञायते असरूपः तत्र स्वरूपः इत्युक्ते रूपं समानम् इति समानं रूपं यस्य सः स्वरूपः न स्वरूपः असरूपः इति नैतत्पुरुषः एवमेव न स्त्री अस्त्री तस्याम् अस्त्रियां वा इति अव्ययपदम् असरूपः प्रथमान्तम् अस्त्रियां सप्तम्यन्तं त्रिपदम् इदं सूत्रं तत्रोपपदं सप्तमी स्थम् इत्यस्मात् तत्र इत्यस्य अनुवृत्तिः अपि च अनुवृत्ति इत्यस्मात् तत्र तथा च उत्सर्गस्य अपवादप्रत्यय बाधकस्य तत्तु अत्र अर्थम् एवं भवति अतः अनुवृत्तिसहितसूत्रम् असरूपः इत्युक्ते अपवादप्रत्ययः वा बाधकः भवति बाधकः अस्त्रियां भवति कुत्र इति प्रश्ने सति अस्मिन् धातु अधिकारे धातु अधिकारः एकनवतितमं तृतीयाध्यायस्य प्रथमपादस्य एकनवतितमं सूत्रात् आरभ्य तृतीयाध्यायस्य अन्तपर्यन्तं धातोः इत्यस्य अधिकारः भवति अस्मिन् धातु अधिकारे किं भवति इति अत्र परिभाषा एतत् सूत्रं किं वदति सूत्रम् इति चेत् सामान्यतया व्याकरणशास्त्रे उत्सर्ग शास्त्रं पूर्वं प्रवर्तते यदि तस्य उत्सर्गशास्त्रस्य बाधकः शास्त्रं भवति तस्य बाधकशास्त्रस्य नाम भवति अपवादः तदेव प्रवर्तते अपवादशास्त्रं बलीयः भवति इति सामान्य परिभाषा परन्तु अस्मिन् धातु अधिकारे किं भवति चेत् यदि उत्सर्गसूत्रस्य प्रत्ययः अपि च अपवादसूत्रस्य प्रत्ययः द्वयोः रूपे असमानः भवतः तदा अपवादसूत्रम् उत्सर्गसूत्रं विकल्पेन एव बाधते अतः रूपद्वयम् अपि साधु यदि उत्सर्गसूत्रं प्रवर्तते तस्य रूपम् अपि साधु यदि अपवादसूत्रं प्रवर्तते तस्य रूपम् अपि साधु इति सूत्रं वदति परन्तु अस्य सूत्रस्य कार्यं केवलं स्त्रीप्रत्ययानां विषये न प्रवर्तते स्त्रीप्रत्ययानां विषये तु अस्य सूत्रस्य प्रवाहः न भवति तदेव अस्त्रियाम् इति उक्तमस्ति अतः स्त्रीप्रत्ययानां विहाय धात्वधिकारे पठितानां सूत्राणां विषये यत्र उत्सर्ग अपवाद इत्यस्य प्रसङ्गः भवति तदा उत्सर्गसूत्रस्य प्रत्ययः अपि च अपवादसूत्रस्य प्रत्ययः यदि
अपवादसूत्रं विकल्पेन उत्सर्गसूत्रं बाधते इति सूत्रस्य अर्थः। सम्यक् वा भगिनि? समीचीनं समीचीनं सम्यक्। इत्युक्ते अत्र स्वरूपः इत्युक्ते समानरूपम्, इत्संज्ञकवर्णानां लोपानन्तरं समानरूपं, ययोः प्रत्ययोः तयोः रूपं समानं, तौ अस्वरूपौ। ययोः प्रत्ययोः इत्संज्ञकवर्णानां लोपानन्तरं रूपं समानं नास्ति तर्हि तौ अस्वरूपौ। अत्र सामान्यतया अष्टाध्याय्यां कथं सूत्रचिन्तनं भवति इति चेत् तत्र किञ्चित् सूत्रम् उत्सर्गसूत्रं, तस्य किञ्चित् सूत्रम् अपवादसूत्रं, तर्हि अपवादशास्त्रमेव प्रवर्तते। उत्सर्गसूत्रं प्रबाद्य अपवादशास्त्रं प्रवर्तते, इत्युक्ते द्वयोः अपि प्रवृत्तिः इति कुत्रापि नास्ति। सामान्यतया उत्सर्गसूत्रं प्रबाद्य अपवादसूत्रं प्रवर्तते, तत्र स्वरूपं वा अस्वरूपं वा इति न पश्यामः। स्वरूपं वा भवतु अस्वरूपं वा भवतु, सामान्यतया अष्टाध्याय्याम् अपवादशास्त्रम् उत्सर्गसूत्रं प्रबाद्य प्रवर्तते इति सामान्यव्यवहारः। परन्तु अस्मिन् धातु अधिकारे इत्युक्ते 3191 इति आरभ्य तृतीयाध्यायस्य अन्तपर्यन्तम् अत्र विशेषवार्ता वर्तते। वासरूपो अस्त्रियाम् इत्युक्ते स्त्री अधिकारे स्त्रीप्रत्ययं विहाय अथवा स्त्रीप्रत्ययान् विहाय तृतीयाध्याये ये स्त्रीप्रत्ययाः सन्ति तान् विहाय तत्र प्रत्ययोः रूपं समानं नास्ति। प्रत्ययोः रूपं समानम्, असरूपः प्रत्ययोः रूपं समानं नास्ति। तदानीं तत्र अपवादसूत्रम् उत्सर्गसूत्रं विकल्पेन बाधते, इत्युक्ते एकस्मिन् पक्षे बाधते एकस्मिन् पक्षे न बाधते। तर्हि एकस्मिन् पक्षे अपवादसूत्रं प्रवर्तते, अन्यस्मिन् पक्षे उत्सर्गसूत्रमपि प्रवर्तते। असरूपप्रत्ययः इत्युक्ते प्रत्ययोः रूपं समानं नास्ति। उदाहरणम् अग्रे पश्यामः। परन्तु यत्र प्रत्ययोः रूपं समानम् अस्ति तत्र तु अपवादशास्त्रमेव प्रवर्तते। उत्सर्गसूत्रं प्रबाद्य अपवादशास्त्रमेव प्रवर्तते यत्र रूपं समानमस्ति। रूपं समानं नास्ति चेत् तत्र विकल्पेन प्रवर्तते इति एव विषयः अस्ति इति अत्र परिभाषासूत्रं वर्तते। तर्हि असरूपः अपवादप्रत्ययः उत्सर्गप्रत्ययं विकल्पेन बाधते। असरूपः अस्ति चेत्, स्वरूपः अस्ति चेत् नित्यमेव बाधते। तत्तु सामान्यव्यवहारः यथा अस्ति तथा। स्वरूपः अस्ति चेत् सामान्यव्यवहारः, अपवादसूत्रम् उत्सर्गसूत्रं नित्यं बाधते। परन्तु असरूपः वर्तते चेत् स्त्री अधिकारं विहाय असरूपप्रत्ययः उत्सर्गप्रत्ययं विकल्पेन बाधते इति अत्र सूत्रार्थः अस्ति। सरलमेव, अवगम्यते चेत् सरलमेव अस्ति, क्लेशः नास्ति। अत्र प्रश्नः अस्ति वा भगिनी? स्त्री अधिकारे अपि अपवादभूतसूत्रं नित्यं भवति इति अस्ति। अस्तु, तर्हि इदानीम् अग्रे गच्छामः। अस्तु, सरला भगिनी भवती पठतु। एतस्य असमानरूपस्य उदाहरणरूपेण पूर्वकृदन्त उत्तरकृदन्तप्रकरणेषु विहिताः प्रत्ययान् द्रष्टुं शक्यन्ते। यत्र तव्यत् तव्यानीयर इति सूत्रेण विहित तव्यत् प्रत्ययः उत्सर्गः अस्ति, तं विकल्पेन बाधित्वा अनीयर तथा अचो यत् इति सूत्रेण यत् इति प्रत्ययः प्रवृत्तः भवति। अनुबन्धलोपानन्तरम् एतेषां रूपाणि क्रमशः तव्य अनीय तव्य द्विवारं भवेत् न? तव्यत् तव्या अनीयर न, तत्तु अस्ति। द्वयोः रूपे भेदः नास्ति, अतः एकवारमेव प्रदर्शितं। द्वयोः अपि इत्संज्ञकवर्णानां लोपानन्तरं तव्य इति एव तिष्ठति। अस्तु, तव्य अनीय तथा य इति परस्परं भिन्ना। अनीयर य इति यत् इति अचो यत्, तस्मात् रैट्, यत् य
इति परस्परं भिन्नानि असमानरूपाणि अवशिष्यन्ते अतः एतेषां वैकल्पिकाः प्रयोगाः सिद्ध्यन्ति एवमेव रोल् तृचौ इति सूत्रे उत्सर्गभूतं रोल् प्रत्ययं यस्य अनुबन्धलोपे वु अक अवशिष्यते विकल्पेन बाधित्वा तृच् इति प्रत्यय तृ इति रूपेण प्रवर्तते। इदानीम् उदाहरणं दत्तम् अस्ति स्वरूप स्वरूप किं तो इति कृदन्त प्रकरणे यत् पूर्वकृदन्त वा उत्तरकृदन्त प्रत्यया सन्ति एक सूत्रमस्ति तव्यत् तव्य अनियर् अनुबन्धलोपानन्तरं तव्यत् तकारस्य हलन्त्यनेन संज्ञा तव्य अवशिष्यते अनियर् रेफस्य संज्ञा भूत्वा अनुबन्धलोपानन्तरम् अनीय इति अवशिष्यते। द्वितीयसूत्रमस्ति तेषां तव्यत् प्रत्यय उत्सर्ग सूत्रमस्ति तव्यत् तव्यत् अनियर् इति उत्सर्गसूत्रमस्ति इति तव्यत् प्रत्यय उत्सर्ग भवति विकल्पेन बाधित्वा अनियर् तथा अचो यत् इति सूत्रेण तो अनियर् इति द्वितीयसूत्रमस्ति या समानसूत्रमस्ति तव्यत् तव्यत् अनियर् भगिनी? एकमेव सूत्रमस्ति तव्यत् तव्यत् अनियरः इति। तर्हि तव्यत् इति उत्सर्गमस्ति अनियर् इति अपवादसूत्रम्। अचो यत् अत्रि तस्मात् अपि य अवशिष्यते तो इति असमानरूप भवति तव्य अनीय य तयोः तेषाम् असमानरूपम् अस्ति तो असमानरूपाणि यदि अवशिष्यन्ते तो तत्र वैकल्पिकप्रयोगाः सिद्ध्यन्ति। तो धातु अधिकारे यद् एतेषां यदि प्रसक्तिः अस्ति तो तत्र वैकल्परूप भवति। वैकल्परूप इत्युक्ते न केवलं यद् परसूत्रं यथा यत् अस्ति तो य इत्यस्य एव प्रसक्ति भवेत् अपवादभूत किन्तु इति नास्ति। तव्य अनीय य तयोः एकपक्षे भवति एकपक्षे य भवति इति अस्ति। अन्यम् अस्ति नुवल् तृचौ तत्र नुवल् इति अपि अनुबन्धलोपानन्तरं वु अवशिष्यते तो वयं जानीमः युवारनकौ अनेन अक इति भवति तत्र विकल्पेन बाधित्वा तृच् प्रत्ययः तृ इति तस्य असमानरूपः अस्ति तृच् तो तत्र यदि बाध्यबाधकं भवति तृच् रोवल् वयं जानीमः कर्तृ अर्थे भवति वु प्रत्यय तृच् अपि कर्तृ अर्थे अस्ति तो तत्र तृ इति अपवादसूत्रेण कृत्वा तस्य बलाबलचिन्तने प्रसक्ति भवति किन्तु अस्मिन् अधिकारे द्वयोः प्रसक्ति भवति एकपक्षे तृ एकपक्षे वु इति तस्य अधिकारे पाठकः इत्यपि वक्तुं शक्यते अथवा पाठक वा पठिता इति भवति। पठिता पाठकः इत्यपि वक्तुं शक्नुमः अथवा पठिता इत्यपि वक्तुं शक्यते क्लेशः नास्ति। एवमेव पठितव्यम् इति वक्तुं शक्यते अथवा पठनीयम् इति वक्तुं शक्यते अथवा पाठ्यम् इति वक्तुं शक्यते क्लेशः नास्ति। इत्युक्ते कर्मणि प्रयोगे मया पाठः पठनीयः इति अहं वक्तुं शक्नोमि अथवा मया पाठः पठितव्यः इति अहं वक्तुं शक्नोमि अथवा मया पाठः पठनीयः इति वक्तुं शक्नोमि मया पाठः पाठ्यः इत्यपि वक्तुं शक्यते। क्लेशः नास्ति। इत्युक्ते यथा कथञ्चित् वक्तुं शक्यते। यतोहि विकल्पेन बाधते असरूपप्रत्ययः तव्यत् इत्यस्य रूपं भिन्नम् अनीयर् इत्यस्य रूपं भिन्नम् इत्संज्ञकवर्णानां लोपानन्तरं तव्य अनीय अनन्तरं य इति अस्ति। तत्र सर्वत्र एतेषां प्रत्ययानां रूपं समानं नास्ति अन्ततो गत्वा इत्संज्ञकवर्णानां लोपानन्तरं। तर्हि असरूपः अस्ति चेत् अत्र तव्य इति आदौ उक्तं पाणिनिना अतः तदेव उत्सर्गसूत्रं। तर्हि तद् उत्सर्गसूत्रं विकल्पेन बाधते अतः एकस्मिन् पक्षे बाधते अन्यस्मिन् पक्षे न बाधते अतः रूपद्वयमपि सम्भवति।
आम् अतः यथा कथञ्चित् वक्तुं शक्यते। अतः एव यदा वयं वाक्यं वदामः तदानीं मया पाठः पठनीयः इति अपि अहं वक्तुं शक्नोमि, अथवा मया पाठः पठितव्यः इति अपि वक्तुं शक्नोमि, क्लेशः नास्ति। सो यदि भाषा इति स्त्रीलिङ्ग भवति तो भाषा पठनीया, भाषा पठनीया वा पठितव्या पठ्या, तत्र एक एव रूप भवेत्, यत् इति आगच्छति, तत्र मया भाषा पठ्या इति भवेत्, पाठ्या पाठ्या पाठ्या। अस्तु, आमाम्। इत्युक्ते तत्र कर्मपदं यत्किमपि भवतु नाम, कर्मपदस्य विषयः नास्ति, भाषा वा भवतु, कथा वा भवतु, यत्किमपि भवतु, पाठः वा भवतु, परन्तु तत्र पठितव्यः, पठनीयः, पाठ्यः इति भिन्नं भिन्नं रूपम् अस्ति। अत्र यदा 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 मया वाक्यस्य प्रयोगः क्रियते तदानीम् एवमेव वक्तव्यम् इति नास्ति, एवमेव वक्तव्यम् इति नास्ति। अतः मया पाठः पठितव्यः इति अपि अहं वक्तुं शक्नोमि, अथवा मया पाठः पठनीयः। इत्युक्ते तत्र छात्राद्वयं वर्तते चेत् एकः छात्रः एवं वदति मया पाठः पठनीयः इति वदति, अन्यः वदति मया पाठः पठितव्यः इति वदति। तर्हि किम् उचितम् इति चेत् द्वयमपि उचितम्। अवगतम्। हा, परन्तु यदि अपवादशास्त्रं नित्यमेव बाधते, कुत्रचित् इदानीं घै इति प्रत्ययः अस्ति, तस्य तिन् इति प्रत्ययः, तिन् प्रत्ययः स्त्रीप्रत्ययः, तिन् प्रत्ययः स्त्रीप्रत्ययः, तर्हि अस्त्रियाम् इति उक्तम् इति कृत्वा स्त्रीप्रत्ययस्य विषये वास्वरूपो अस्त्रियाम् इति सूत्रस्य कार्यं न भवति। अतः तत्र तिन् प्रत्ययः नित्यं बाधते। अतः तत्र मतिः इति वक्तव्यं चेत् मतिः इत्येव वक्तव्यं, तत्र भक्तिः इति वक्तव्यं चेत् भक्तिः इत्येव वक्तव्यं, तत्र अन्यत् किमपि वक्तुं न शक्यते खलु इति। तत्र नित्यं बाधते। अस्तु, तर्हि इदानीम् अग्रे गच्छामः। तर्हि अग्रे किं ठ्य इति अचोयत् सूत्रेण न भवति खलु? किमस्ति? पाठ्य इत्यत्र तु अधिवृद्धिः अस्ति खलु, अन्यत् किमपि भवति खलु? पठधातुः हलन्तधातुः, अतः तत्र ऋहलोर्ण्यत् इति भवेत्। अहम् एवमेव अचोयत् इति उक्तं, मम उदाहरणे तु ऋहलोर्ण्यत् भवेत्, यत् प्रत्ययः न ण्यत् प्रत्ययः भवेत्। उदाहरणे पट् धातोः उदाहरणे ण्यत् भवेत्, अतः एव पाठ्यम् इति मया उक्तं। तत्र अत उपधायाः इत्यनेन वृद्धिः तत्र भवति, परन्तु करपत्रे तु अचोयत् इति उक्तं। अजन्तधातुः अस्ति चेत् अचोयत्। अस्तु, तर्हि इदानीं किं वंशी भगिनी पठितुम् इच्छति वा अथवा शक्यते वा? आमां पठामि भगिनि। अस्तु, एकनिमिषः। अस्तु, अधोभागे अस्ति किल? अस्तु, परन्तु यत्र द्वयोः प्रत्ययोः अनुबन्धलोपानन्तरं रूपं समानं भवति तत्र विकल्पः न भवति, अपि तु अपवादशास्त्रम् उत्सर्गं नित्यमेव बाधते। यथा अचोयत् इत्यनेन विहितः यत् इति प्रत्ययः, तथा रुहलोर्ण्यत् इत्यनेन विहितः ण्यत् इति प्रत्ययः। ण्यत् इति प्रत्ययः यत् इति प्रत्ययं नित्यमेव बाधते। अत्र यद्यपि अनुबन्धलोपात् पूर्वं यत् योगः तथा ण्यत् नकारः योगः यकारः योगः तत्र नकारः या अकारः भवेत् न भगिनि, अकारः योगः तकारः इति रूपद्वयं भिन्नं दृश्यते। तथापि नानुबन्धकृतमासरूपम् इति परिभाषायाः अनुसारेण केवलम् इत्संज्ञवर्णानाम् अनुबन्धानाम् आधारेण प्रत्ययेषु असमानता न स्वीकार्या। अस्तु, अनुबन्धलोपे सति द्वयोः अपि प्रत्ययोः केवलं य मात्रमेव शेषं तिष्ठति। अतः एतौ समानरूपौ प्रत्ययौ स्तः।
एतेन कारणेन अत्र नित्यबाध्यबाधकभावः भवति। अर्थात् यत्र ण्यत् प्रवर्तेत तत्र यत् प्रत्ययस्य प्राप्तिः नित्यमेव बाधिता भवति। अस्तु, सूत्रस्य विवरणम् अग्रे अनुवर्तते। तत्र पूर्वं तु असमानरूपं यदि प्रत्ययौ द्वौ असमानरूपं स्तः तत्र तु विकल्पेन बाधते इति दृष्टं। तव्यत् अनियर् इति द्वयोः रूपम् असमानमस्ति इति कारणात् तत्र विकल्पेन उत्सर्गसूत्रम् अग्रिमं सूत्रं बाधते। परन्तु यत्र द्वयोः प्रत्ययोः अनुबन्धलोपानन्तरं रूपं समानं भवति तत्र विकल्पः न भवति, अपि तु तत्र अपवादसूत्रम् उत्सर्गसूत्रं नित्यमेव बाधते। इत्युक्ते तत् उदाहरणं पश्यामः। अचोयत् इति सूत्रेण यत् प्रत्ययः विहितः अस्ति, अपि च रुहलोण्यत् इति सूत्रेण ण्यत् प्रत्ययः विहितः अस्ति। अचोयत् इति सूत्रेण यदा अनुबन्धलोपानन्तरं तकारः हल्यन्तम् इति सूत्रेण अनुबन्धलोपं तस्य लोपः इत्यनेन अनुबन्धलोपः भवति। य इति अवशिष्यते, यकारः अकारः इति अवशिष्यते। तथा च ण्यत् इति प्रत्ययः तत्र तु नकारः सुटु इति सूत्रेण अपगच्छति, तकारः तु हलन्त्यम् इति सूत्रेण अपगच्छति। तस्मात् य अवशिष्यते इति कारणात् द्वयोः प्रत्ययोः यथा तत्र अनुबन्धलोपानन्तरं समानं रूपं भविष्यति तत्र तेषां तत्र नित्यमेव अपवादसूत्रं नित्यमेव उत्सर्गसूत्रं बाधते। तत्र एका परिभाषा अस्ति। सारूप्यम् इति परिभाषायाः आधारेण असमानता तु कदा भवति इत्युक्ते तत्र अनुबन्धलोपानन्तरम् एव द्रष्टव्यमस्ति, न तु तस्मात् पूर्वम्। अनुबन्धलोपानन्तरं यदि द्वयोः प्रत्ययोः रूपं समानमस्ति तस्मात् एव तत्र अपवादसूत्रम् उत्सर्गसूत्रं नित्यमेव बाधते। अतः तत्र नित्यं बाध्यबाधकभावः सर्वदा भवति, यतोहि रूपं समानमस्ति, प्रत्ययोः रूपं समानमस्ति। अपि च तत्र परिभाषायाः आधारीकृत्य तत्र अनुबन्धलोपानन्तरम् एव तेषां ग्रहणं भवति। परिभाषायाः अर्थः मया न ज्ञायते भगिनी, परन्तु भवती यदि विवृणोति तत्र सम्यक् भवति इति चिन्तयामि। समीचीनं वा भगिनि? आमामां सम्यक् अस्ति भगिनि। इत्युक्ते परिभाषायाः अर्थः सः एव। इत्युक्ते अत्र सम्पूर्ण अष्टाध्याय्यां यत्र यत्र प्रत्ययोः मध्ये सारूप्यम् अस्ति वा न वा इति यदा वयं पश्यामः तदानीम् इत्संज्ञकवर्णानां लोपानन्तरमेव वयं पश्यामः। इदानीं यत् इत्संज्ञकवर्णानां लोपात् पूर्वं तयोः रूपम् असरूपमेव खलु, यत् ण्यत् असरूपं। तर्हि यत् ण्यत् इत्युक्ते असरूपम् अस्ति, परन्तु असरूपम् इति तदानीं न वदामः। सारूप्यं वा असारूप्यं वा इति कथं पश्यामः इत्युक्ते वित्संज्ञकवर्णानां लोपानन्तरमेव वयं पश्यामः। इत्युक्ते अष्टाध्याय्यां अनुबन्धेन कृतम् असारूप्यं न स्वीकर्तव्यम्। इत्युक्ते यत् ण्यत् इति अनुबन्धेन तत्र असारूप्यम् अस्ति। तत्र तकारस्य इत्संज्ञा, ण्यत् इत्यत्र नकारतकारयोः इत्संज्ञा इति अनुबन्धलोपात् पूर्वं यत् ण्यत् इति अनुबन्धकृतमस्ति। अनुबन्धकृतम् असारूप्यं न स्वीकर्तव्यम्। ययोः प्रत्ययोः मध्ये केवलम् अनुबन्धस्यैव भेदः अस्ति, परन्तु अवशिष्टः भागः समानः अस्ति। तर्हि तत्र तौ प्रत्ययौ असरूपौ न भवतः, अपि तु स्वरूपौ एव स्वीक्रियते। यत् ण्यत् इत्यत्र अनुबन्धसहितं यदा वयं पश्यामः तदानीम् असरूपम् इति वयं वदामः, परन्तु वस्तुतः असरूपं नास्ति। अत्र
तयोः प्रत्ययोः मध्ये भेदः केवलम् इत्संज्ञकवर्णानाम् एव इत्संज्ञकवर्णानां लोपः जायते चेत् तत्र य इति समानमस्ति उभयत्र अतः एतादृशप्रसङ्गेषु नानुबन्धकृतम् असारूप्यम् इत्युक्ते अनुबन्धेन यद् सारूप्यं कृतं तद् न स्वीक्रियते अनुबन्धेन कृतं सारूप्यम् वर्णेन अथवा वर्णैः कृतम् असारूप्यं न स्वीक्रियते इत्संज्ञकवर्णानां लोपानन्तरं सारूप्यं वा असारूप्यं वा इति वयं पश्यामः अतः नानुबन्धकृतम् असारूप्यम् इत्यस्य प्रयोजनं तु वास्वरूपस्त्रियाम् इति सूत्रे दृश्यते खलु अत्र स्वरूपः वा स्वरूपः वा कथं पश्यामः इति चेत् नानुबन्धकृतम् असारूप्यम् इति परिभाषायाः बलेन वयं द्रष्टुं शक्नुमः अत्र सूत्रद्वयं अथवा प्रत्ययद्वयं स्वरूपं वा स्वरूपं वा इति परिभाषायाः सहायेन द्रष्टुं शक्नुमः इत्युक्ते इत्संज्ञकवर्णानां लोपानन्तरमेव अस्माभिः दृश्यते तावदेव बुद्धं वा अत्र कोऽपि प्रश्नः अस्ति भगिनि तर्हि तत्र न अनुबन्धकृतम् असारूप्यम् इत्येव अस्ति किल तत्र न अनुबन्धकृतम् असारूप्यम् अस्तु इत्युक्ते अनुबन्धसहितम् अनुबन्धेन कृतम् अनुबन्धः इत्युक्ते इत्संज्ञकवर्णः वर्णैः असारूप्यं न इत्संज्ञकवर्णैः असारूप्यं न अस्तु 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 अवगतम् ओके तर्हि अवगतं चेत् अग्रे गच्छामः इदानीम् अग्रे किम् अरुणा भगिनी पठति वा नमस्ते भगिनि नमस्कारः परन्तु यत्र द्वयोः प्रत्ययोः अग्रिमपरिचयः क्षम्यताम् एतस्य असमान अस्मिन् वा असरूपे अधिकारे व्याकरणशास्त्रस्य सामान्यविशेषनियमः उत्सर्ग अपवादभावः स्पष्टीकृतः शास्त्रे यत् इति सामान्य प्रत्ययः उत्सर्गप्रत्ययः अस्ति यं बाधितुं ञत् इति विशेषप्रत्यय अपवाद आगच्छति अयं बाधः नित्यं भवति अर्थात् यत्र विशेषविषयप्रत्यये तत्र ञत् इति प्रत्यय एव भवति यत् इति प्रत्ययस्य प्रवृत्तिः न जायते अधुना वयं सूत्रं वा अस्वरूप स्त्रियाम् इत्युक्तम् विवरणं उत्सर्ग अपवाद भाव कथं भवति इति सामान्यतया यत् सामान्यप्रत्ययः अतः उत्सर्गप्रत्ययः अस्ति चेत् तत् बाधितुं विशेषप्रत्ययः अपवादप्रत्यय यत् ञत् इति आगच्छति अत्र नित्यं बाधं भवति किमर्थम् इति चेत् विशेषविषयप्रत्यय प्रत्ययते तत्र ञत् इति प्रत्यय एव भवति यत् इति प्रत्यय अत्र किमर्थं नित्यं भवति क्षम्यतां भगिनि यत् प्रत्ययः उत्सर्गः अस्ति आं भगिनि यत् उत्सर्गः अस्ति ञत् अपवादः अस्ति तयोः रूपं समानम् इत्संज्ञकवर्णानां लोपानन्तरम् उभयत्र य इति एव अवशिष्यते यत्र रूपं समानं तत्र अपवादसूत्रम् उत्सर्गं नित्यं बाधते ओके अतः अत्र ञत् एव प्रवर्तते न तु यत् ओके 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 अनन्तरं यत् एव अवशिष्यति उत्सर्गसूत्र अपि यत् एव अस्ति तत् सामान्यतया
अस्ति ततः नित्यं अपवादसूत्रं नित्यम् उत्सर्गसूत्रं बाधयति। अतः अत्र हलन्तधातुः अस्ति चेत् ण्यत् एव प्रवर्तते। तत्र हलन्तधातुः अस्ति चेत् यथा तत्र ऋकारान्तधातुः हलन्तधातुः त्यजामः, तत्र उत्सर्गापवादः नास्ति। ऋकारान्तधातुः तत्र ऋहलोर्ण्यत् इत्यत्र ऋकारान्तधातुः अस्ति खलु। तर्हि ऋकारान्तधातुः अस्ति चेत् तत्र अचो यत् इति सूत्रस्य प्रसक्तिः अस्ति, अपि च ऋहलोर्ण्यत् इति सूत्रस्य अपि प्रसक्तिः अस्ति। उभयत्र प्रत्ययः अत्र स्वरूपः अस्ति। तर्हि अस्मिन् प्रसङ्गे यत् भवति वा ण्यत् भवति वा इति प्रसङ्गे अत्र ऋहलोर्ण्यत् इति अपवादशास्त्रम् अस्ति। द्वयोः प्रत्ययोः रूपं समानम्। अतः अत्र ऋहलोर्ण्यत् इति सूत्रम् अचो यत् इति सूत्रं नित्यमेव बाधते। अतः केवलं ऋहलोर्ण्यत् इति सूत्रमेव कार्यं करोति। ण्यत् इति प्रत्ययः एव आयाति, न तु यत् प्रत्ययः। अत्र विकल्पेन नास्ति, नित्यमेव बाधते। अतः केवलं ण्यत् प्रत्ययः एव आयाति ऋकारान्त धातुः चेत्। धन्यवादः खलु। तर्हि कृ इति धातुः अस्ति, कृ धातुः। तर्हि कृ इति एकक्षणं भगिनि, कृपया म्यूट् मध्ये भवतु, प्रतिध्वनिः अस्ति। अत्र कृ इति धातुः अस्ति। कृ धातुः ऋकारान्तधातुः, कृ धातुः ऋकारान्तधातुः। अतः अचो यत् इत्यनेन तत्र अजादिधातुः अस्ति चेत् अचो यत् इत्यनेन यत् प्रत्ययः स्यात्। इदानीं ऋहलोर्ण्यत् इत्यनेन ऋकारान्तधातुः चेत् तत्र ण्यत् प्रत्ययः भवेत् ऋहलोर्ण्यत् इत्यनेन। तर्हि इदानीं द्वयोः मध्ये किं सूत्रं कार्यं करोति? अचो यत् इति उत्सर्गसूत्रं, ऋहलोर्ण्यत् इति अपवादसूत्रं। सामान्यतया अपवादसूत्रम् उत्सर्गसूत्रं बाधते, परन्तु अत्र वयं पश्यामः चेत् अत्र प्रत्ययस्य रूपं किम् अस्ति, समानमस्ति वा असमानमस्ति वा इति वयं पश्यामः। अत्र यत् ण्यत् अनयोः रूपं समानम्। इत्संज्ञकवर्णानां लोपानन्तरं तयोः रूपं समानं। यत्र स्वरूपप्रत्ययौ स्तः तत्र अपवादशास्त्रं नित्यमेव उत्सर्गशास्त्रं बाधते। अत्र वासरूपस्त्रियाम् इत्यस्य प्रसक्तिः नास्ति स्वरूपप्रत्ययः चेत्। अतः अत्र ऋहलोर्ण्यत् इत्येव कार्यं करोति। अतः कार्यम् इति रूपं, कृधातुतः कार्यम् इति रूपं, यदि यत् प्रत्ययः कार्यं करोति तर्हि कार्यम् इति स्यात्। कार्यम् इति अनिष्टरूपं, कार्यम् इति एव रूपं। तत्र विकल्पेन भवति इति चेत् कार्यम् इति रूपद्वयं स्यात्, परन्तु तथा नास्ति। अत्र केवलं कार्यम् इति एव रूपम् अस्ति तत्र। एवमेव हृधातुः हार्यम् इति रूपद्वयं नास्ति, केवलं हार्यम्। ओके, अवगतं। धन्यवादः। अस्तु भगिनी, अच् प्रत्यय एव परे भवेत्, तदा यत् अच् इति धातु अच् भवेत् न, तत्र किमस्ति, अजन्तधातुः, अजन्तात् धातोः यत् प्रत्ययः भवति। अजन्तधातुः चेत् यत् प्रत्ययः भवति, हलन्तधातुः चेत् ण्यत् प्रत्ययः भवति। ऋकारान्तधातुः अपि ण्यत् एव भवति, न तु यत्। ओके, तर्हि इदानीम् अग्रिमपरिच्छेदः अस्ति तत्र स्त्रियाम् इति। तत्र किम् उमा भगिनी पठितुमिच्छति वा? पठामि भगिनि, श्रूयते वा? आम्। स्त्रियाम् इत्यस्मिन् अधिकारे वासरूपविधिः न प्रवर्तते। तत्र स्त्रियां किम् इत्यनेन स्त्री पुटी इत्यनेन किम् इति उपसर्गप्रत्ययस्य अप्रत्ययात् न, उपसर्गप्रत्ययः न, सम्यक्तया पठतु। उत्सर्गप्रत्ययः। उत्सर्गप्रत्ययस्य अप्रत्ययात् 33202 इत्यनेन आ इति प्रत्ययः नित्यं बाधकः। 102 202 न 102। सारी 102 102 इत्यनेन आ इति प्रत्ययः नित्यं बाधकः भवति। यद्यपि एतयोः द्वयोः प्रत्यययोः स्वरूपं भिन्नं वर्तते,
तथापि तयोः मध्ये बाध्यबाधकभावः वैकल्पिक अभूत्वा नित्यः एव भवति। एतस्मादेव कारणात् चिकीर्षा विशीर्षा इत्यादयः शब्दाः अप्रत्ययान्ताः एव सिद्ध्यन्ति, न तु तिङ् प्रत्ययान्ताः। ओके, सैड् डैवर्षन् इति स्त्रियाम् इत्यस्मिन् अधिकारे न, किमर्थं डैवर्षन्? because we are reading something else, so suddenly something about न सूत्रे अस्त्रियाम् इति उक्तं, तदेव अत्र अस्त्रियाम् इति सूत्रे उक्तं खलु। अस्त्रियाम् इत्युक्ते स्त्रियां न भवति इत्यर्थः, तस्य उदाहरणम् अत्र दीयमानमस्ति। स्त्रियां वास्वरूपो स्त्रियाम् अस्त्रियां स्त्रियां न भवति, तर्हि इदानीं स्त्री अधिकारे प्रत्ययद्वयं वर्तते चेत् उत्सर्ग अपवादप्रत्ययः वर्तते चेत् अपवादप्रत्ययः एव प्रवर्तते। यतोहि अत्र यद्यपि रूपं यद्यपि भिन्नम् अस्तरूपं, सामान्यतया अस्तरूपप्रत्ययः अस्ति चेत् विकल्पेन बाधः भवेत्, तर्हि तिन् प्रत्ययः अपि भवेत् अप्रत्ययः अपि भवेत्, परन्तु अत्र तथा नास्ति। अत्र स्त्रियां परिभाषासूत्रस्य प्रवृत्तिः नास्ति, वासरूप स्त्रियाम् इत्यस्य प्रवृत्तिः नास्ति इति कृत्वा अत्र तिन् प्रत्ययः उत्सर्गप्रत्ययः, अप्रत्ययः अपवादप्रत्ययः, तर्हि अप्रत्ययः एव भवति, तिन् प्रत्ययः न भवति, अपवादप्रत्ययः अप्रत्ययः एव भवति, न तु तिन् प्रत्ययः। यतोहि यद्यपि असरूपम् अस्ति, परन्तु स्त्रियां वासरूप स्त्रियाम् इत्यस्य प्रवृत्तिः नास्ति। अतः सामान्यनियमः, अपवादशास्त्रम् उत्सर्गशास्त्रं नित्यं बाधते। किं प्रतिपादयतु? उमा भगिनी प्रतिपादयतु। कुत्र गतवती? स्त्रियाम् इत्यस्मिन् अधिकारे वा अस्वरूपविधिः न प्रवर्तते। वै तत्र स्त्रियां किम् इत्यनेन किम् इति उत्सर्गप्रत्ययस्य आप्रत्ययात् इत्यनेन आ इति प्रत्ययः नित्यं बाधकः भवति। ओके, आप्रत्ययः बाधकः भवति तिङ् प्रत्यये उत्सर्गप्रत्ययस्य आप्रत्ययात्। ओके, अत्र द्वयोः प्रत्ययोः स्वरूपं भिन्नः वर्तते। द्वयोः प्रत्ययोः यत्र तिङ् as well as स्त्रियाम् इत्यस्मिन् अधिकारे वा असरूपविधिः न प्रवर्तते। ओके, यद्यपि एतयोः द्वयोः प्रत्ययोः स्वरूपं भिन्नं वर्तते। ओके, दो आगच्छति, तत्र द्वयोः प्रत्ययोः स्वरूपं भिन्नं, तथापि तयोः मध्ये बाध्यबाधकभावः वैकल्पिकः अभूत्वा नित्यः एव भवति। एतस्मादेव कारणात् चिकीर्षां विशीर्षाम् इत्यादयः शब्दाः अप्रत्ययान्ताः एव सिद्ध्यति, न तु तिङ् प्रत्ययान्तः। ओके, तो अत्र तिङ् प्रत्ययः न आगच्छति, किन्तु अप्रत्ययः एव आगच्छति। यत्र चिकीर्षा विहीर्षा इत्यादयः शब्दाः तदेव। इत्युक्ते अत्र भावे स्त्रीलिङ्गे धातुतः तिङ् प्रत्ययः भवति। भावार्थे स्त्रीलिङ्गे धातुतः तिङ् प्रत्ययः भवति इति सामान्यसूत्रमस्ति। अप्रत्ययात् इति किं वदति इति चेत् यत्र प्रत्ययान्तशब्दः वर्तते, प्रत्ययान्तधातुः वर्तते चेत् स्त्रियाम्
इति प्रत्ययः एव भवति तिन् प्रत्ययस्य अपवादः अस्ति अप्रत्ययः इत्युक्ते यस्य धातोः अन्ते प्रत्ययः वर्तते इत्युक्ते सनाद्यन्तदातवः इत्यनेन यत्र तत्र सनादिप्रत्ययः कश्चन विधीयते खलु धातुतः यथा सन् प्रत्ययः विधीयते चेत् चिकीर्ष इति प्रातिपदिकं लभ्यते चिकीर्ष इति सनन्त धातुः प्रत्ययान्तः वर्तते सन् प्रत्ययान्तः वर्तते तर्हि चिकीर्ष इत्यस्मात् तिन् प्रत्ययः भवति वा चिकीर्ष इति अपि धातुः अस्ति भावे चिकीर्ष इति धातुतः तिन् प्रत्ययः भूत्वा तत्र किमपि रूपं भवति वा नो चेत् तत्र अप्रत्ययः भवति वा इति चेत् तत्र चिकीर्ष इति प्रत्ययान्तः वर्तते तिन् प्रत्ययस्य प्रसङ्गे प्रत्ययान्तः अप्रत्ययान्तः इति किमपि न उक्तं धातुतः भावे तिन् प्रत्ययः भवति स्त्रीलिङ्गे इति उक्तं चिकीर्ष इत्यपि धातुः अतः अत्रापि तिन् प्रत्ययः भवेत् परन्तु अत्र तिन् प्रत्ययं प्रबाद्य अप्रत्ययः भवति अप्रत्ययः इत्यस्य स्वरूपं भिन्नं तिन् प्रत्ययस्य स्वरूपं भिन्नं तिन् प्रत्ययः ति इति अवशिष्यते ति इति अवशिष्यते इत्संज्ञकवर्णानां लोपानन्तरम् अप्रत्यये अ इति अवशिष्यते इदानीं ति अपि च अ अनयोः रूपं समानं नास्ति अतः असरूपप्रत्ययः सामान्यतया असरूपप्रत्ययः अस्ति चेत् अप्रत्ययः तिन् प्रत्ययं विकल्पेन बाधते तर्हि द्वयमपि भवेत् खलु इति प्रश्ने सति वयं वदामः अत्र प्रत्ययद्वयमपि स्त्रियाम् अस्ति स्त्रीलिङ्गे अस्ति तिन् प्रत्ययः स्त्रीलिङ्गे भवति अप्रत्ययः अपि स्त्रीलिङ्गे भवति अतः स्त्रीलिङ्गे प्रत्ययः अस्ति चेत् असरूपविधिः न भवति अत्र वासरूपस्त्रियाम् इत्यस्य प्रवृत्तिः नास्ति अस्त्रियाम् इति उक्तत्वात् अत्र स्त्रीलिङ्ग अधिकारे विकल्पेन भवति इति नास्ति अतः नित्यमेव बाधते अप्रत्ययः तिन् प्रत्ययं नित्यमेव बाधते अतः एकं चिकीर्षा जिहीर्षा इत्येव रूपं भवति न तु तत्र तिन् प्रत्ययं योजयित्वा अन्यत् रूपं तत्र न भवति प्रत्ययान्तधातुः वर्तते चेत् अवगतं वा एतावता इति उक्तम् आं भगिनि अवगतं भगिनि अस्तु समीचीनं तर्हि एतद् यद् उक्तं वासरूपो स्त्रियाम् इति तद् मनसि निधाय इदानीं सूत्राणि वयं पठामः पुनः एकवारम् आरम्भतः पठामः पूर्वमपि पठितं परन्तु पुनः एकवारं पठामः इदानीम् अग्रे एकैकं सूत्रं स्वीकृत्य वयम् अग्रे गच्छामः इदानीं पुनः अन्यत्र न गच्छामः अत्र पुनः एकैकं सूत्रं स्वीकृत्य इदानीं यदा वयं पठामः तदानीम् अस्माकं मनसि आयाति किम् अस्ति उत्सर्गसूत्रं किम् अस्ति अपवादसूत्रं तयोः रूपं समानं वा असमानं वा किं भवति कीदृशरूपं भवेत् इति अत्र वयं चिन्तनं कर्तुं शक्यते तदर्थम् अत्र उक्तम् इत्युक्ते कुत्रचित् यदा यदा लिख्यते अत्र व्याख्यानेषु नः अपवादः कः अपवादः इति वदति तदानीं तत्र किमर्थम् अपवादः इति प्रश्नः जायते खलु तदानीं वयं द्रष्टुं शक्नुमः एतद् उत्सर्गः अस्ति एतद् अपवादः अस्ति इति वयम् अवगन्तुं शक्यते तर्हि इदानीम् अत्र शोभा भगिनी पठतु वदः स्तुति क्यप्ष इति सूत्रं पूर्वमपि पठितं वदतु भगिनी क्षम्यताम् अद्य पठितुं न शक्नोमि तत्र फोन् माध्यमेन अस्मि तत्र पठितुं न शक्नोमि मम सङ्गणके एतानि सूत्राणि न दृश्यन्ते भगिनी तर्हि रेकार्डिङ्ग् शृणोमि भवत्याः सङ्गणकम् अस्माकं विषयं न इच्छति तदर्थं न दृश्यते न दृश्यते एव भगिनी तत्र केवलं यत् भवती नूतनतया स्थापितवती तत् किमपि न दृश्यते तत्र करपत्रं तु अस्ति बहुवारं कृतवती तत्र सङ्गणकेन लागिन् कर्तुम् अपि प्रयत्नं कृतवती तत्रापि क्लेशः अस्ति तर्हि अद्य प्रायः शृणोमि अस्तु शृणोतु अनन्तरं तत्र लागौट् कृत्वा पुनः लागिन् करोतु तदानीं तदपि कृतवती तत्र कुकीस् डिलीट् कृत्वा पुनः योजयतु तदानीं भवेत् अस्तु तथा एव करोमि अस्तु तर्हि उषा भगिनी पठतु अस्तु भगिनि श्रूयते वा भगिनि तत्र मेल् करपत्रे उपपदसमासः इति सब् हेडिङ्ग् अधः लिङ्क् अस्ति तद् नुदतु उपपदसमासः तत्र सूत्रं करोति इति सूत्रकारः वेट् ऐ टेल् यू द हेडिङ्ग्
03B हा तत् 03B तत्तु अस्ति मम पार्श्वे तत्र उपपदसमासस्य उदाहरणम् इति अस्ति प्रायः पाठस्य अन्ते तत्र पाठस्य अन्ते यु केन् सी वन् ब्लू लिङ्क् न अत्र वंशी भगिन्या लिङ्क् प्रेषितमस्ति न मम पार्श्वे प्रथममेव लिङ्क् आसीत् किन्तु तत् यत् इदानीं तत्र विजयलक्ष्मी भगिनी वदति तत् न दृष्टं यतोहि फोन् माध्यमेन इदानीं तत्र अस्तु इदानीं पश्यामि आमां धन्यवादः भगिनी तद् नुदतु आमां कृतवती इदानीं दृश्यते आम् इदानीं प्राप्तं धन्यवादः भगिनी अहं पठामि इदानीम् एव योजितवती साहाय्यम् अस्ति चेत् अहं वदामि साहाय्यं न भवती पठितुं न शक्नोति अथवा शृणोति चेत् नास्ति चिन्ता अन्य कोऽपि न अहं पठितुं शक्नोमि भगिनी मम पुरतः करपत्रम् अस्ति सङ्गणकमपि अस्ति ऐपेड् अपि अस्ति ओके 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 भगिनी अत्र किमपि नूतनं नास्ति अतः संशयः न भवेत् यतोहि 2-3 पठितम् इदं सूत्रं वदः सुपि क्यप् च ओके अस्तु भगिनी प्रयत्नं करोमि वदः सुपि क्यप् च सूत्रार्थः अस्ति अनुपसर्गः इति वर्तते वदे धातोः सुबन्ते उपपदे अनुपसर्गे क्यप् प्रत्ययः भवति चकारात् यच्च सूत्रे विद्यमानस्य च शब्दस्य प्रभावेण क्यप् प्रत्ययेन सह यत् प्रत्ययः अपि विकल्पेन भवति क्यपः अपवादः ब्रह्मोद्यं ब्रह्मवद्यं the speaking reciting or discussing of Brahman satyodhyam satyavadyam the speaking of truth anupasarge iti kim pravadah iti chet atra kyap na bhavati apitu ghai iti pratyayah supi iti kim vadanam अत्र क्यप् इति प्रत्ययः न विधीयते चकारः यदर्थः तेन यदपि भवति न श्रूयते खलु किमपि न श्रूयते भगिनी मध्ये मध्ये भग्नः जायते उषा भगिनी किमपि न श्रूयते पुनः पठतु किमपि न श्रूयते भगिनी न श्रूयते भगिनी पुनः योजयतु अस्तु तर्हि इदानीं किञ्चित् विजयलक्ष्मी भगिनी पठतु भगिनी योजयति चेत् सा पठतु स्तुति इति किं वदनम् अत्र क्यप् इति प्रत्ययः न विधीयते आगतवती वा चकारः यदर्थः तेन यदपि भवति ब्रह्मवद्यं सत्यवद्यं सूत्रे चकारेण यत् प्रत्ययः अपि विधीयते पूर्वस्मात् सूत्रात् यत् प्रत्ययः विधीयते च इति ग्रहणं क्रियते सूत्रे अतः पूर्वस्मात् सूत्रात् यत् इति प्रत्ययः अपि विकल्पेन भवति अतः वद् इति धातोः अनुपसर्गे यदा उपपदसंज्ञा भवति तदा सुप् योगे उपपदसुप् योगे वद् धातोः
क्यप् प्रत्ययः विधीयते तदा ब्रह्मोद्यम् इति रूपं सिद्ध्यति। अपि च इति ग्रहणात् यत् इति प्रत्ययः अपि भवति। तत्र यत् प्रत्यययोजनेन ब्रह्मवद्यम् इति अपि उपपदसमासरूपेण सिद्ध्यति। अत्र सुपि इति किमर्थम् उक्तम् इति चेत् वदनम् अत्र क्यप् इति प्रत्ययः न विधीयते। चकारः यदर्थः तेन यद् अपि भवति ब्रह्मवद्यं। भगिनी एतत् अहं विस्मृतवती, सुपि इति किं? वदनम् अत्र क्यप् इति प्रत्ययः न विधीयते। वदनम् इति तु कृदन्तम् इति वा? न, अत्र इत्युक्ते प्रवादः इति वदति वा? कुत्र पठति भवती? अत्र सूत्रार्थः इति अस्ति खलु, तत्र सूत्रार्थे अन्तिमवाक्यं सुपि इति किं? वदनम् अत्र क्यप् इति प्रत्ययः न विधीयते। वदनम् इति कृदन्तः इति कृत्वा वा अत्र क्यप् प्रत्ययः न विधीयते? न, इत्युक्ते अत्र किम् अस्ति? सुपि इत्युक्ते सुपि इति सप्तम्यन्तम् अस्ति खलु। सप्तम्यन्तम् इत्युक्ते तत्र उपपदं सप्तमी स्तम्। सुपि उपपदे अनुपसर्गे सुपि उपपदे वद धातुतः क्यप् प्रत्ययः भवति। विकल्पेन क्यप् प्रत्ययः भवति, यत् च भवति। वदनम् इत्यत्र सुपि उपपदं नास्ति खलु। यथा ब्रह्म उद्यम् इत्यत्र ब्रह्मोद्यम्, अत्र एवं ब्रह्म इति शब्दः अथवा अन्यशब्दः नास्ति। अतः केवलं वदनम् इति अस्ति। केवलं वदनम् अस्ति इति चेत् सुपि इति नास्ति, सुबन्तम् उपपदं नास्ति इति कृत्वा अत्र क्यप् प्रत्ययः न भवति। सुप् इति सुपि इति अस्ति। अतः वद् धातोः सह सुबन्तरूपं यदा योजयते, यथा ब्रह्म योगः वद्, तत्र एव क्यप् अपि च यत् प्रत्ययः योजयित्वा उपपदसमासः भवति, रूपं भवति ब्रह्मोद्यं। यत् प्रत्ययस्य रूपं भवति ब्रह्मवद्यम्। एवमेव सत्योद्यं, सत्यवद्यम्। अत्र ब्रह्म अपि च सत्य इति सुबन्तः, अतः उपपदसमासः इति उपपदसमासः भवति। अनुपसर्गसुबन्तः वद् धातुना सह। इत्युक्ते अत्र किञ्चित् इतोपि वदतु। अत्र वासरूपो स्त्रियाम् इति सूत्रस्य विषये वदतु। अत्र वासरूपो स्त्रियाम् इत्यस्य विषये वदतु। स्त्रियाम् इत्यस्य विषये अत्र यत् प्रत्ययः स्त्रीप्रत्ययः नास्ति, अपि च क्यप् इत्यपि स्त्रीप्रत्ययः नास्ति। अतः अस्त्रियाम् इत्यस्य अत्र प्रसक्तिरेव नास्ति। अत्र अस्त्रियाम् इति किमर्थं वदति? स्त्रियां विषयः नास्ति खलु। अत्र किमर्थम् अस्त्रियाम् इति वदति? अत्र अस्त्रियाम् इत्यस्य तु अत्र प्रसक्तिः नास्ति। स्वरूपः अस्ति वा इति पश्यामश्चेत् स्वरूपः नास्ति। यत् प्रत्ययस्य य इति अवशिष्यते, क्यप् प्रत्यये क्यप् प्रत्यये अपि य इति एव अवशिष्यते। अतः स्वरूपप्रत्ययाः सन्ति। प्रत्ययौ स्तः स्वरूपौ प्रत्ययौ स्तः। अतः अत्र
वैकल्पिकं न बाधते उत्सर्ग अपवादद्वयोः वैकल्पिकं रिलेशन् नास्ति अपि च नित्यबाधक बाध्यबाधक सम्बन्धः अस्ति उत्तमं नित्यबाधकबाधकसम्बन्धः अस्ति तथापि अत्र रूपद्वयं दृश्यते खलु ब्रह्मोद्यं ब्रह्मवद्यं तत् कथं इति उक्त्वा चकारेण अन्यथा चकारः इति वक्तव्यम् इति नास्ति अत्र अपवादः नित्यमेव बाधते परन्तु अत्र चकारः इति उक्तत्वात् अत्र द्वयमपि भवति इति अर्थः खलु digging out the answers from me किं किं you're digging out the answers from me मननं कृत्वा उत्तरं मम मनसि अस्ति कुत्रापि परन्तु कुत्रचित् ओके नास्ति चिन्ता भगिनी अत्र कृपया म्यूट् करोतु उषा भगिनी एकवारं वदतु सूत्रार्थः कः इति क्रमेण वदतु अस्तु भगिनि इदानीं श्रूयते वा इदानीमेव श्रूयते पूर्वं न श्रुतम् ओके पूर्वं we were in the mountain area भगिनि now we have come down okay वदः सुपि क्यप्च वदः सुपि क्यप्च इति सूत्रम् अस्ति सुपि इति सप्तम्यन्तं पदं सुप् इत्यस्य सप्तम्यन्तं पदम् इत्यनेन तत्रोपपदं सप्तमी स्तम् इत्यनेन उपपद संज्ञा भवति सुबन्तम् इदानीम् उपपदसंज्ञा भवति अत्र वद् धातोः सुबन्तम् उपपदं संज्ञा अस्ति चेत् वद् धातोः कृते ख्यप् इति प्रत्ययः अपि अस्ति इति सूत्रं वदति ख्यप् इति प्रत्ययः अपि अस्ति इति चेत् च इत्यनेन यत् इति प्रत्ययः अपि भवति ब्रह्मोद्यं ब्रह्मवद्यम् इति द्वयोः रूपाणि दत्तं ब्रह्मोद्यम् इति ह्यप् इत्यनेन इति मम चिन्तनं ब्रह्मवद्यम् इति यत् प्रत्ययेन इत्यनेन अत्र ब्रह्मोद्यं ब्रह्मवद्यं द्वयोः रूपमपि प्रसक्तिः अस्ति यतोहि अत्र स्त्रियाम् इति अधिकारे नास्ति स्त्रियाम् इति अधिकारे नास्ति इत्यनेन वासरूपो स्त्रियाम् इत्यनेन रूपाणि सरूपः अस्ति ख्यत् अपि च यत् रूपाणि सरूपः अस्ति सरूपः न रूपाणि स्वरूपः अस्ति इति न भगिनि रूपाणि स्वरूपः अस्ति इति तथा मा वदतु अत्र रूपाणि नास्ति रूपे स्वरूपे सः रूपे पुनरेकवारं वदतु भगिनि न अत्र प्रत्ययोः रूपं समानम् अस्ति अतः स्वरूपौ प्रत्ययौ स्तः स्वरूपौ प्रत्ययौ स्तः ख्यप् अपि च यत् यकारः एव अस्ति इत्यनेन स्वरूपे प्रत्ययौ स्तः अत्र स्वरूपे प्रत्ययौ स्तः इत्यनेन बाध्यबाधक वा स्वरूपो वा असरूपो स्त्रिया इति असरूपः अस्ति चेत् बाधकः विकल्पेन भवति इत्युक्ते उत्सर्गसूत्रमपि उत्सर्गसूत्रेण यत् प्रत्ययः भवति तदपि अस्ति अपि च बाधकसूत्रेण यत् प्रत्ययः भवति तदपि प्रसक्तिः अस्ति इति तत्र असरूपः प्रत्ययौ स्तः चेत् तथा बाधकप्रत्ययः यत् नास्ति ख्यप् प्रत्ययः एव बाधकप्रत्ययः यत् प्रत्ययः उत्सर्गप्रत्ययः यत् प्रत्ययः उत्सर्गप्रत्ययः बाधकसूत्रेण इदानीं ख्यप् च इति अस्ति इत्यनेन ख्यप् भवति स्वरूपे प्रत्ययौ स्तः इत्यनेन वा स्त्रियां देन् विकल्पेन बाधकः नास्ति खलु विकल्पेन बाधकः नास्ति देन् नित्यमेव बाधकः प्रत्ययः नित्यम् एव यत् प्रत्ययं नित्यमेव बाधकं
भवेत् परन्तु अत्र क्यप् च इति उक्तम् इत्यनेन वा चकारग्रहणेन चकारग्रहणेन अस्तु एकं क्षणं चकार अहं वदामि तदनन्तरं वदतु यतोहि इति वा भवती प्रश्नं पृष्टवती खलु इति वा इति तदर्थम् अहं वदामि अस्तु चकारग्रहणेन अत्र विकल्पेन भवति यद्यपि सामान्यतया न भवेत् परन्तु अत्र चकारग्रहणेन विकल्पेन भवति वदतु इदानीम् आम् सूत्रं वदति वदः सुपि क्यप् च इति च इत्यनेन विकल्पेन भवति इति यत् प्रत्ययः विकल्पेन अपि क्यप् प्रत्ययेन सह यत् प्रत्ययः अपि विकल्पेन प्रसक्तिः भवति इत्यनेन रूपद्वयं दृष्टं ब्रह्मोद्यम् अपि च ब्रह्मवद्यं रूपद्वयमपि साधु इति अपि च तत्र अनुपसर्गे इति किं तद् वदतु अनुपसर्गे इति किं किमस्ति अरुणा भगिनी किम् उक्तवती अरुणा भगिनी ओके वदतु अनुपसर्गे इति किम् अत्र क्यप् न भवति इति तु घञ् इति प्रत्ययः आम् अनुपसर्गे सत्योद्यं सत्योद्यम् इति क्यप् प्रत्ययः सत्यवद्यम् इति यत् प्रत्ययः अनुपसर्गे इति किम् अत्र क्यप् न भवति अपि तु घञ् इति प्रत्ययः क्यप् इति नास्ति सत्योद्यं कृते वा सत्योद्यं सत्यवद्यं सत्योद्यं सत्यवद्यम् इत्यस्य विषये नास्ति अनुपसर्गे इति किम् इत्युक्ते सूत्रे अनुपसर्गे इति किमर्थम् अनुवृत्तिः अस्ति अनुपसर्गे इति अनुवर्तते अत्र अस्मिन् सूत्रे पूर्वस्मात् सूत्रात् अनुपसर्गे इत्युक्ते उपसर्गः न भवेत् उपपदं सुबन्तं भवेत् परन्तु उपसर्गः न भवेत् उपपदम् उपसर्गं उपसर्गं विहाय अन्यत् सुबन्तं भवेत् अस्तु भगिनि परन्तु प्रवादः इत्यत्र प्र इति उपसर्गः अस्ति खलु अतः सूत्रं कथं प्रवर्तते पदः सुपि क्यप् च इति सूत्रं न प्रवर्तते उपसर्गः वर्तते इति कृत्वा अतः क्यप् प्रत्ययः न भवति परन्तु अन्यः कश्चन प्रत्ययः भवति यथा घञ् अथवा अन्यप्रत्ययः अस्तु एवं सुपि इति किम् इत्यस्य अर्थः कः सुपि इति किं वदनम् इति अत्र रूपं दत्तम् अत्र क्यप् इति प्रत्ययः न विधीयते वदनम् इति ल्युट् प्रत्ययः इव दृश्यते चकारः यदर्थः तेन यदपि भवति सुपि इति किम् इति वदनम् इत्यस्य कृते सुपि इति नास्ति वदनम् इति अत्र उपपदं नास्ति उपपदं नास्ति न वदनं यत् प्रत्ययः विधीयते इति चेत् एकक्षणं भवती मिश्रणं करोति भवती जानाति उपपदं नास्ति इति उक्तवती खलु उपपदं नास्ति इति उक्तवती उपपदं नास्ति चेत् तर्हि क्यप् प्रत्ययः यत् प्रत्ययः न विधीयते अत्र उपपदम् अपेक्षितं सुबन्तम् उपपदं वदनम् इत्यत्र उपपदं नास्ति अतः क्यप् प्रत्ययः न विधीयते अस्तु उपपदं नास्ति इति सुपि इति किम् इति चेत् सुपि इति अत्र उपपदसंज्ञा तेन एव दीयते सुबन्तकृते सप्तमी विभक्तौ अस्ति इत्यनेन अत्र वदनम् इत्यस्य कृते उपपदसंज्ञा नास्ति इत्यनेन क्यप् प्रत्ययः न विधीयते भगिनि आम् अत्र वदनम् इत्यत्र वदनम् इति शब्दात् अत्र वद् धातुः अस्ति वद् धातोः पूर्वं सुबन्तम् उपपदं नास्ति उपसर्गं विहाय अन्यत् उपपदं नास्ति यदि अन्यत् इति इदानीं ब्रह्म प्लस् वद् इति अस्ति चेत् तत्र ब्रह्मोद्यम् इति भवति
परन्तु केवलं वद् अस्ति चेत् तदानीं तत्र तु वद्यं वद्यं वोद्यम् इति न भवति, यतोहि सुबन्तं नास्ति खलु। ब्रह्म प्लस् वद्, ब्रह्म प्लस् वद् प्लस् क्यप्, ब्रह्म प्लस् वद् प्लस् यत्। ब्रह्म एव नास्ति चेत् तत्र कथं क्यप् अथवा यत् भवेत्। अतः अत्र वदनम् इति भिन्नप्रत्ययः एव भवति। अत्र अन्यत् किं भवति इत्यत्र अस्माकं तात्पर्यं नास्ति, परन्तु अत्र यद् सूत्रमस्ति तस्य प्रवृत्तिः न भवति इत्यत्रैव तात्पर्यम्। ब्रह्मोद्यम् अत्र ब्रह्म इति सुबन्तम् उपपदसंज्ञा अस्ति, तदेव देन् अनन्तरं वद् धातोः कृते यत् प्रत्ययः अपि च क्यप् प्रत्ययः। इदानीं वदनम् इत्यस्य कृते वद् धातोः एव अस्ति, उपपदमपि पूर्वं नास्ति। वदनम् इत्यस्य कृते सुपि इति एव अपि नास्ति। सुपि एव उपपदं, सुपि इति सप्तम्यन्तमेव तत्र उपपदरूपेण, सुपि उपपदरूपेण भवेत्। अत्र नास्ति। अस्तु अस्तु भगिनि, धन्यवादः। अत्र स्पष्टता अस्ति वा भगिनि? एवमेव क्षम्यतां भगिनि, एवमेव सर्वत्र अस्माकं सूत्रस्य चिन्तनं भवति। उपसर्गे इति किं, सुपि इति किम् इत्युक्ते सूत्रे एतानि पदानि सन्ति चेत् अनुवृत्तिरूपेण अथवा सूत्रे साक्षात्, तर्हि किमर्थं तत् पदं, तस्य प्रयोजनं किम् इति वक्तुम् एवं वयं वदामः। उपसर्गः इति पदं नास्ति चेत् किं भवति इति चेत् अनुपसर्गे इति पदम् अत्र नास्ति। इत्युक्ते उपसर्गः वर्तते चेत्, उपसर्गः न भवेत् इति उक्तं सूत्रे, यदि उपसर्गः वर्तते चेत् किं भवति, यथा प्रवादः इत्यत्र, तर्हि तत्र क्यप् प्रत्ययः न भवति। सुपि इति किम्, उपपदं सुबन्तरूपेण न वर्तते चेत् तत्र किं भवति, तर्हि सूत्रस्य कार्यं न भवति इत्येव अर्थः। अस्तु भगिनी, वंशी भगिनी। भगिनी, तत्र वद् धातुतः रुहलोर् ण्यत् इति भवेत्, ण्यत् भवेत् किल, यत् कथं भवति भगिनि? अचो यत् इति सूत्रेण यत् भवति। अत्र यत् प्रत्ययः इत्युक्ते तस्मात् पूर्वं किं सूत्रम् अस्ति इति अस्माभिः न दृष्टं खलु। तस्मात् पूर्वं केन सूत्रेण यत् भवति इति पश्यतु। एवं वा? तत् पश्यतु। अत्र यत् प्रत्ययस्य अचोयत् इति एव भगिनि। अचोयत् इति न, अजन्तधातुः अस्ति चेदेव खलु। अत्र यत् वद् धातुः अजन्तः नास्ति। तर्हि केन सूत्रेण यत् भवति इति चेत् न केवलं यत् इत्यस्य अनुवर्तनं भवति खलु। अचः कस्मात् सूत्र यत् इति तु तत्र एव केवलं सत्यं तत्र अचोयत् इत्यनेन एव यत् प्रत्ययस्य एव विधानमस्ति। अचन्तधातुः भवेत् इति नास्ति, केवलं यत् प्रत्ययस्य चकारग्रहणेन यत् प्रत्ययस्यापि अनुवृत्तिः अत्र अस्ति। अतः प्रत्ययद्वयं भवेत्। अचोयत् इत्यनेन एव यत् इति न। ओके ओके, अनुवृत्त्या आगच्छति यत् प्रत्ययः इति प्रायः समीचीनं वा? आम्, चकारग्रहणेन अनुवृत्त्या आगच्छति। चकारग्रहणेन यत् इत्यस्यापि अनुवृत्तिः भवेत् इत्यर्थः। सत्यम्। अस्तु, ब्रह्मोद्यम् इत्यस्मिन् तत्र कः प्रत्ययः अस्ति भगिनि? तत्र क्यप् अस्ति वा? क्यप् तत्र सम्प्रसारणं भवति खलु, अतः क्यप्। अबुद्ध्यम् अस्ति। अस्तु, ब्रह्मवद्यम् इत्यस्मिन् तु यत् भवति। अस्तु, कित् नास्ति यत् इति। अस्तु अस्तु, समीचीनं भवति। धन्यवादः। ओके, तर्हि इदानीं किञ्चित् अग्रिमसूत्रं प्रति गच्छामः वा? इदानीं सरला भुवो भावे सुबन्ते उपपदे अनुपसर्गे भावे भावार्थे भूधातोः क्यप् प्रत्ययः भवति। सुप् अनुपसर्ग इति अनुवर्तते, यत्तु न अनुवर्तते। ब्रह्मभूयं गतः, ब्रह्मत्वं गतः, attain the state of Brahman. देवभूयं गतः, देवत्वं गतः, attain the state of Deva. भावग्रहणं उत्तरार्थं सुपि इति एव भव्यं भू योगयत्। अनुपसर्ग इति एव प्रभव्यं प्रयोगभू यत्।
धातु अस्ति भू, क्यप् इति प्रत्ययः अस्ति, उपपद संज्ञा अस्ति, उपपदे सुपि अनुपसर्गे। तो पूर्वात् सूत्रात् सुपि क्यप् वध सुपि क्यप् च, तस्मात् सुपि इत्यस्य अनुवर्तनम् अस्ति अपि अनुपसर्गे। तो द्वयोः सप्तमी सम् अनेन सुपि अनुपसर्ग इत्यस्य भवति उपपदसंज्ञा। सुबन्त अनुपसर्ग सति ब्रह्म इति यत् पदम् अस्ति इति सुबन्तपदम् अस्ति, अपि उपसर्ग नास्ति, तो इत्यस्य उपपदसंज्ञा अस्ति भू धातु योगे। तो भू इति भू भावे अस्ति प्रयोगः अस्ति, तो भू धातु योगे क्यप् प्रत्ययस्य विधानम् अस्ति। यदि क्यप् प्रत्यय विधानं भवति तो य इति तो ब्रह्म भूयम् इति भवति। कित् अस्ति तो अनेन गुणः न भवति, तो भूयम् इति भवति, तो ब्रह्म भूयम् आगच्छति उपपदसमास। ब्रह्मभूयं तथैव देवभूयं, देव अपि इति सुबन्तपदम् अनुपसर्ग उपसर्ग नास्ति भूधातु योगे। य क्यप् इति योजनेन तत्र भूयं देवभूयम् इति पदम् उपपदसमासः भवति, देवभूयम् इति अस्ति। तदनन्तरं स्थिति सुपि इति एव किं भव्यं तत्र अस्ति, भूधातु साक्षात् भूधातु अस्ति, तत्र सुबन्तपदं सुपि इति प्रयोगः नास्ति, अपि यत् प्रत्ययस्य अस्ति अनेन भव्यं भवति। कथं भव्यं भवति भूयोग यत् भगिनी? यत् इति आर्धधातुकप्रत्ययः, अनेन भू इत्यस्य भो भवेत्। भो योग यत् भव्यं कथम् आगच्छति? तत्र अन्यत् किमपि सूत्रमस्ति भगिनि। अस्तु, यशोयवयवः इति न, अन्यत् किमपि सूत्रमस्ति। अस्तु, तथैव यदि अनुपसर्ग अस्ति प्र भव्यं, प्र इति उपसर्ग अस्ति, तो भू इत्युक्ते वान्तो इ प्रत्ययः इति अस्ति। वान्तो इ प्रत्ययः उकार उकारयोः यकारादिप्रत्यये परे आव् आदेशौ भवतः। वान्तो इ प्रत्यये इति सूत्रम्। 6179 6170। तथैव यथा प्र भव्यम् अस्ति, प्र इति उपसर्ग अस्ति, तो अस्मिन् सूत्रे अनुपसर्ग भवेत्, तो अतः तस्य प्रसक्ति क्यप् प्रत्यय न योजितम् अस्ति। अत्र प्रभूयम् इति भवति। यथा पूर्वं प्रक्रिया कृत्वा भव्यं पदं भवति, तो प्रभव्यम् इति भवति इति अस्ति। अपि अन्य मम एकः प्रश्नः अस्ति, यदि देवभूयं वयं वदामः भूधातु क्यप् इति, तो तत्र भूधातु इडागमः न करणीयं वा? तत्र क्यप् यकारं विहाय वलादिः नास्ति। अहं ककार इति चिन्तित्वा अनुबन्धलोपानन्तरं कर्तव्यम् इडागमः। अस्तु, धन्यवादः। ओके, इत्युक्ते अत्रापि अस्मिन् सूत्रे अपि भावे एव अस्ति। भावे एव इदं सूत्रं कार्यं करोति, भावार्थे एव। तत्तु भिन्न अधिकारेण भवति। कृत्याः इत्यस्मिन् अधिकारे इदं सूत्रं वर्तते, अतः तत्र कर्मणि भावे एव सूत्रस्य कार्यं भवेत्। अतः पुनः सूत्रे भावे इति वक्तव्यं नास्ति। तथापि भावे इति उक्तं तर्हि उत्तरार्थं, तर्हि अन्यस्मिन् अग्रे यानि सूत्राणि सन्ति तत्र भावग्रहणम् आवश्यकम् इति कृत्वा सूत्रे अस्मिन् सूत्रे भावे इति उक्तम्। वस्तुतः अस्मिन् सूत्रे भावे इत्यस्य आवश्यकता नास्ति, यतोहि इदं सूत्रं कृत्याः इति अधिकारे वर्तते इति कृत्वा अत्र भावे एव, भावे अथवा कर्मणि भवेत्, अत्र भावे भवति। अतः ब्रह्मभूयं गतः, ब्रह्मत्वं गतः इति भावार्थे अस्ति, ब्रह्मत्वं प्राप्तः इति।
अपि अस्मिन् श्रुते वा स्वरूपो अस्त्रियाम् इत्यस्य प्रसक्तिः न भवति कारणं कि एकमेव प्रत्ययः दत्तमस्ति यत् प्रत्ययस्य अनुवृत्तिः नास्ति अत्र न यद्यपि अनुवृत्तिः नास्ति परन्तु तत्र उत्सर्गप्रत्ययः यत् प्रत्ययः अस्ति अत्र अपवादः प्रत्ययः क्यप् प्रत्ययः अस्ति द्वयोः रूपं समानम् अस्ति इति कृत्वा क्यप् प्रत्ययः यत् प्रत्ययं नित्यमेव बाधते इति वक्तव्यम् अस्तु अस्तु नित्यमेव बाधते परन्तु अस्मिन् सूत्रे चकारग्रहणं नास्ति इति कृत्वा यत् प्रत्ययस्यापि विधानम् इति नास्ति तर्हि सुपि इत्येव इत्यस्य अर्थः कः सुपि इत्येव सुपि इति एव सुबन्तपदम् इति उपपदरूपेण भवेत् अत्र भव्यं भू साक्षात् धातु एव अस्ति सुप् प्रत्ययस्य प्रयोगः नास्ति अस्मिन् पदे सुप्रत्ययस्य नाम नास्ति सुबन्तम् उपपदं नास्ति सुबन्तम् उपपदम् अत्र भव्यम् इत्यत्र सुबन्तम् उपपदं नास्ति इत्युक्ते देवभव्यम् इति नास्ति अत्र देवभव्यम् इति देवः इति शब्दः अस्ति चेत् भव्यम् इति न भवति तत्र देवभूयम् इति भवेत् अत्र देवशब्दः नास्ति इति कृत्वा अत्र क्यप्रत्ययस्य विधानं न भवति अत्र उत्सर्गप्रत्ययस्य भूधातुः अजन्तधातुः इति कृत्वा अचोयत् अनेन एवम् उपसर्गे इति किम् इति चेत् प्रभव्यं प्र इति उपसर्गः अस्ति उपपदरूपेण प्र अस्ति चेत् तदानीं तत्र तु क्यप्रत्ययस्य विधानं न भवति भुवो भावे इत्यनेन क्यप्रत्ययस्य विधानं न भवति परन्तु अत्र यत् प्रत्ययस्य विधानं भवति प्रभव्यं प्रभव्यम् इति उपपदसमासः अस्ति वा नास्ति भवती चिन्तयतु उपपदसमासः अस्ति वा न वा इति उपसर्ग सति उपपदमेव नास्ति चेत् कथम् उपपदसमासः उपसर्ग प्र इति उपसर्ग अस्ति सति प्र न इत्युक्ते मया किम् उक्तम् उपपदसमासं कर्तुं तत्र किमपि सूत्रं भवेत् अत्र अचो यत् इति सूत्रेण यत् प्रत्ययस्य विधानं भवति यत् प्रत्ययस्य विधानार्थं सुबन्ते उपपदे इति किमपि न उक्तम् अचो यत् इति सूत्रे अतः अस्तु उपपदसमासः एव नास्ति अत्र तु गतिसमासः भवेत् अस्तु धन्यवादः इदानीं प्रथमं सूत्रं द्वितीयं सूत्रम् अनयोः कः सम्बन्धः अस्ति वा न वा अस्ति सुपि इत्यस्य अपि क्यप् प्रत्ययद्वयोः अनुवृत्तिः अस्ति अस्मिन् किन्तु यत् इत्यस्य अनुवृत्तिः नास्ति यत् इत्यस्य अनुवृत्तिः नास्ति अतः अत्र न मया तादृशप्रश्नः न कृतः अनुवृत्तिः अस्ति वा न वा इति मया न पृष्टः मया पृष्टः अनयोः सूत्रयोः सम्बन्धः अस्ति वा न वा सम्बन्धः अस्ति कः सम्बन्धः इत्युक्ते सम्बन्धः इत्युक्ते उत्सर्ग अपवाद एतादृशसम्बन्धः अस्ति वा इति मम प्रश्नः अनुवृत्तिरूपेण सम्बन्धः इति न अर्थः इत्युक्ते बाध्यबाधकभावः अस्ति वा इति मम प्रश्नः भवती उक्तवती इदानीं क्यप् इति अपवादत्वेन तत् अस्ति तु बाधबाधकभावः एव अस्ति न प्रथमसूत्रस्य द्वितीयसूत्रस्य बाध्यबाधकभावः एव अस्ति इति न मम प्रश्नः अस्ति वदः सुपि क्यप् च इति सूत्रम् अपि च भुवो भावे इत्यनयोः मध्ये सम्बन्धः अस्ति वा इति प्रश्नः वदः सुपि क्यप् च इत्यत्र वद् धातुतः क्यप् प्रत्ययः भिन्नभिन्नधातोः विषये अस्ति खलु अतः सम्बन्धः नास्ति अस्तु द्वयोः सूत्रयोः सम्बन्धः नास्ति परन्तु द्वयोः अपि सूत्रयोः यत् प्रत्ययेन सह सम्बन्धः अस्ति यत् प्रत्ययेन सम्बन्धः अस्ति प्रथमसूत्रे क्यप् प्रत्ययः यत् प्रत्ययं नित्यमेव बाधते तत्र चकारग्रहणेन यत् प्रत्ययः अपि विकल्पेन भवति द्वितीयसूत्रे चकारग्रहणं नास्ति इति कृत्वा क्यप् प्रत्ययः यत् प्रत्ययं नित्यमेव बाधते तावदेव
अस्तु अनयोः सूत्रयोः मध्ये कोऽपि सम्बन्धः नास्ति खलु अनयोः सूत्रयोः मध्ये कोऽपि सम्बन्धः नास्ति वास्वरूपो विधि इति नास्ति किमपि अतः रूपम् एकमेव रूपं भवति किल भगिनि देवभूयं गतः इति प्रत्ययः भवति ब्रह्मभूयं तावदेव अस्तु अपवादबलेन प्रायः तत्र एकमेव प्रत्ययः दीयते अस्तु या ब्रह्मभूयम् इत्येव प्रत्ययः यदि तत्र यत् प्रत्ययः अपि भवति चेत् तत्र भव्यं देवभव्यम् इति रूपं नास्ति अत्र देवभव्यम् इति रूपं नास्ति तत्र केवलं देवभूयम् इत्येव रूपम् अस्तु तर्हि कोऽपि प्रश्नः चेत् वदन्तु नो चेत् अत्र एव स्थगनं कुर्मः इदानीं सूत्रद्वयं दृष्टम् अस्तु तर्हि इदानीं धन्यवादः नमस्कारः किं नमस्कारः भगिनी धन्यवादः किम् उक्तवती वयं किम् उक्तवती सरला भगिनी स्पष्टा इदानीम् अधिकं भवति अद्य ओके ओके हा हा सर्वदा एवमेव इत्युक्ते अस्य अर्थः कः एकवारं वर्गे पठामः एकवारं गृहे पठामः चेत् स्पष्टता जायते इति अर्थः भगिनि सत्यं धन्यवादः धन्यवादः नमस्कारः